वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावये हृद्यं करुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यं शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाक् भवति श्रीरामभक्तिभाक् भवति श्रीरामभक्तिभाक् भवति। वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावये हृद्यं करुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यं शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाक् भवति श्रीरामभक्तिभाक् भवति श्रीरामभक्तिभाक् भवति।                                                                                                                   वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावये हृद्यं करुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यं शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाक् भवति श्रीरामभक्तिभाक् भवति श्रीरामभक्तिभाक् भवति।  वीताखिलविषयेच्छं
वीक्षयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावये हृद्यं करुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यं शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति